श्रीः श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीबुधकौशिकविरचितं श्रीरामरक्षास्तोत्रम् श्रीरङ्गरामानुजमहादेशिकाय नमः। अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः श्रीसीतारामचन्द्रो देवता अनुष्टुप्छन्दः। सीताशक्तिः श्रीमद्हनुमान् कीलकम् श्रीरामचन्द्रप्रीत्यर्थे रामरक्षास्तोत्रजपे विनियोगः। अदध्यानं ध्यायेदाजानुबाहुं त्रिदशरथनुषं बद्धपद्मासनस्थं पीतं वासो वासानां नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्गारूढसीता मुगकमलमिलल्लोचनं नीरदाभं नानालङ्कारदीप्तं तततमोरुज्जडामण्डनं रामचन्द्रम्। अधस्तोत्रं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महाबाधकनाशनं ध्यात्वा नीलोद्बलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेदं जटामुकुटमण्डितं सासितोनधनुर्बाण पाणिं नक्त अञ्जरान्धकं स्वलीलया जगत्रादु माविर्भूतमजं विभुं राम रक्षां पठेत् प्राज्ञः पावग्नीं सर्वकामतां शिरो मे राघव पादुपालं दशरथात्मजः कौसल्येयो दृशौ पादो विश्वामित्रप्रियश्रुति घ्राणं पादो महत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पादो कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पादो भुजौ भग्नेशकार्मुकः करौ सीतापतिः पादो हृदयं जामदग्न्यजित् मध्यं पादो करत्वंसि नाभिं जाम्बवदाश्रयः सुग्रीवे सकटिपादो शक्तिने हनुमत्प्रभुः ऊरुरघुत्तमः पादो रक्षकुलविनाशकृत् जानुनीसेदुकृत्पादो जङ्गे दशमुखान्धकः पादौ विभीषणश्रीदः पादो रामोऽखिलं वपुः एतां रामफलोपेदां रक्षां यः सुकृती पठेत् सशिरायुसुखी पुत्री विजयी विनयी भवेत् पादालभूदलव्योमचारिणश्चारिणः न द्रष्टुमभिशक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न
लिप्यते पापैर्मुक्तिं मुक्तिं च विन्दति जगच्चैत्रैकमन्त्रेण रामनाम्नामभिरक्षितं यः कण्ठे धारयेत् तस्य करस्था सर्वसिद्धयः वज्रपञ्जरनामेतं यो रामकवचं स्मरेत् अव्याहदाज्ञः सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामकल्पवृक्षाणां विरामसकलाभताम् अभिरामस्त्रिलोकानां राम श्रीमान् स नः प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ श्रीकृष्णाजिनाम्बरौ फलमूलासिनौ तान्दौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षकुलनिहन्तारौ त्रायेतां नो रघुत्तमौ आतसञ्जधनुषा दिशुस्पृशा वक्षया सुगनिशङ्गसङ्गिनौ रक्षणाय मम रामलक्ष्मणा वक्रदपदि सदैव गच्छताम् सन्नद्धकवची खड्गी चापबाणतरो युवा गच्छन्मनोरथान्नच्च रामबाधु स लक्ष्मणः रामो दाशरथी सूरो लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञे च पुराणपुरुषोत्तम जानकीवल्लभ श्रीमानप्रमेय पराक्रमः इत्येतानि जपे नित्यं मद्भक्तश्रद्धयान्वितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः रामं दूर्वातलश्यामं पद्माक्षं वेदवाससं सुवन्दीनाभैर्दिव्यैर्न ते संसारिणो नराः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताया पदये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरदाग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम नाम चरणं भव राम राम
श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृह्णामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ चरणं प्रपद्ये। माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुः नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरदो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनादं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं चरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमदां वरिष्ठं वादात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कवितासागां वन्दे वाल्मीकिकोकिलम् आबदाममहत्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं भर्जनं भवबीजानां मर्जनं सुखसम्पदां दर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमो रामाय तस्मै नमः रामान्नास्ति परायणं वरदरं रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम मामुत्तर श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने इति श्रीरामरक्षास्तोत्रं समाप्तम्। सर्वं श्रीकृष्णार्पणमस्तु। अडियेन् रामानुजदासन्। लोकाः समस्ताः सुखिनो भवन्तु, सर्वे जनाः सुखिनो भवन्तु।